ॐ गोपिका जीवनस्मरणं गोविन्द गोविन्द इति श्रीमद्भागवतमहापुराणं पञ्चमस्कन्धः अथ दशमोऽध्यायः। श्रीशुक उवाच अथ सिन्धुसौवीरपते रघुघनस्य व्रजत इक्षुमत्यास्तटे तत्कुलपतिना शिबिकावागपुरुषान्वेषणसमये दैवेनोपसादितः स द्विजवर उपलब्धः एष पीवायुवा संहननाङ्गो गोकरवद्धुरं वोढुम् अलम् इति पूर्वविष्टिगृहीतैः सह गृहीतः प्रसभम् अतदर्ह उवाह शिबिकां स महानुभावः यदा हि द्विजवरस्य इषुमात्रावलोकानुगतेः न समाहिता पुरुषगतिः तथा विषमगतां स्वशिबिकां रघुघन उपधार्य पुरुषानधिवगताः हे वोढारः साध्वतिक्रमत किमिति विषमं मुह्यते यानम् इति अतत ईश्वरवचः सोपालम्बम् उपाकर्ण्य उपायतुरीयात् शङ्कितमनसः तं विज्ञापयां बभूवुः न वयं नरदेव प्रमत्ता भवन्नियमानुपताः साध्वेव वगामः अयम् अधुनैव नियुक्तोऽपि न धृतं व्रजति नानेन सह वोढुमुह वयं पारयाम इति सांसर्गिको दोष एव नूनं एकस्यापि सर्वेषां सांसर्गिकानां भवितुमर्हतीति निश्चित्य निशम्य कृपणवचो राजा रघुघनः उपासितवृद्धोऽपि निसर्गेण बलाद्धृतः ईषद्वुत्थितमन्युः अविस्पष्टब्रह्मतेजसं जातवेदसं इव रजसावृतमतिराह अहो कष्टं भ्रातः व्यक्तं परिश्रान्तो दीर्घमध्वानम् एक एव भूयिवान् सुचिरं नातिपीवान् संहननाङ्गो जरसा चोभद्रुतो भवान् सखेनो एवापर एते सङ्घट्टिन इति बहुविप्रलब्धोऽप्यविद्यया रचितद्रव्यगुणकर्माशय स्वचरमकलेवरे वस्तुनि संस्थानविशेष अहं ममेत्यानद्यारोपित मिथ्या प्रत्ययो ब्रह्मभूतस्तूष्णीं शिबिकां पूर्ववधुवाह अत पुनः स्वशिबिकायां विषमगतायां प्रकुपित उवाच रघुघनः किमितमरे त्वं जीवन्मृतो मां कतर्तीकृत्य भर्तृशासनमतिचरसि प्रमत्तस्य च ते करोमि चिकित्सां दण्डपाणिरिव जनताया यथा प्रकृतिं स्वां भजिष्यस इति एवं भगवबद्धमपि भाषमानं नरदेवाभिमानं रजसा तमसानुविद्धेन मधेन तिरस्कृताशेष भगवत्प्रियनिकेतं पण्डितमानिनं स भगवान् ब्राह्मणो ब्रह्मभूतः सर्वभूतसुहृदात्मा योगेश्वरचर्यायां नातिव्युत्पन्नमतिं स्मयमान इव विगतस्मय इदमाह ब्राह्मण उवाच
त्वयोदितं व्यक्तम् अविप्रलब्धं भर्तुः समे स्याद्यधिवीरभारः गन्तुर्यदि स्यादधिगम्यमध्वा पीवेति राशो न विदां प्रवादः स्थौल्यं कार्श्यं व्यादय आदयश्च क्षुत्रुद्भयं कलिरिच्छा जरा च निद्रा रतिर्मन्युरागं मदशुचो देहेन जातस्य हिमेन सन्ति जीवन्मृतत्वं नियमेन राजन् आद्यन्तवध्यद्विकृतस्य दृष्टं स्वस्वाम्यभावो ध्रुवयीढ्य यत्र तर्हि उच्यते सो विधिकृत्य योगः विशेषबुद्धेर्विवरं मनाक्ष पश्याम यन्न व्यवहारतोऽन्यत् क ईश्वरस्तत्र किमीशितव्यं तथापि राजन् करवाम किं ते उन्मत्तजडवत्स्वसंस्थां गतस्य मे वीरचिकित्सितेन अर्थः कियान् भवता शिक्षितेन स्तब्धप्रमत्तस्य च पिष्टपेशः श्रीशुक उवाच ये तावदनुवादपरिभाषया प्रत्युदीर्य मुनिवर उपशमशीलः उपरतानाज्ञनिमित्त उपभोगेन कर्मारब्धं व्यपनयन् राजयानमपि ततोवाह स चापि पाण्डवेय सिन्धुसौवीरपतिः तत्त्वजिज्ञासायां सम्यक् श्रद्धयाधिकृताधिकारः तद्हृदयग्रन्थिमोचनं द्विजवचाश्रुत्य बहुयोगग्रन्थसम्मतं त्वरयावरुह्य शिरसा पादमूलम् उपसृतः क्षमापयन् विगतं नृपदेवस्य उवाच कस्तव निगूढश्चरसि द्विजानां बिभर्षि सूत्रं कथमोऽवधूतः कस्यासि कुत्रत्ययिहापि कस्मात् क्षेमाय नश्चेदसि नोत शुक्लः नाहं विशङ्के सुरराजवज्रात् न त्र्यक्षशूलान् न यमस्य दण्डात् नाग्न्यर्कसोमानिलवित्तपास्त्रात् शङ्के भृशं ब्रह्मकुलावमानात् तद्ब्रूह्य सङ्गो जडवन्निगूढ विज्ञानवीर्यो विचरस्य पारः वचांसि योगग्रथितानि साधो नः क्षमन्ते मनसापि भेतुम् अहं च योगेश्वरम् आत्मतत्त्वविधां मुनीनां परमं गुरुं वै प्रष्टुं प्रवृत्तः किमि कारणं तत् साक्षाद्धरिं ज्ञानकलावतीर्णम् स वै भवान् लोकनिरीक्षणार्थम् अव्यक्तलिङ्गो विचरत्यपि स्वित् योगेश्वराणां गतिमन्दबुद्धिः कथं विचक्षीत गृहानुबन्धः दृष्टश्रमः कर्मत आत्मनो वै भर्तुर्गन्तुर्भवतश्चानुमन्ये यथा सतो धानयनाद्यभावात् समूलयिष्टो व्यवहारमार्गः स्थाल्यग्नितापात् पयसोभितापः तत्तापतस्तण्डुलगर्भरन्दिः देहेन्द्रियास्वाशय सन्निकर्षात् तत्संसृतिः पुरुषस्यानुरोधात् शास्ताभिगोप्ता नृपतिः प्रजानां यः किङ्करो वै न पिनष्टि पिष्टं
स्वधर्ममाराधनमच्युतस्य यदीहमानो विजहात्यगौगम् तन्मे भवान् नरदेवाभिमान मधेन दुच्चीकृतः सत्तमस्य कृषीष्टमैत्री दृशमार्तपन्तो यथा तरे सदवध्यानमङ्गः न विक्रिया विश्वसुहृत्सकस्य साम्येन वीताभिमतेस्तवापि महद्भिमानात् स्वकृताद्धिमातृं नङ्क्ष्यध्याधूरादपि शूलपाणिः। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे दशमोऽध्यायः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।